इतोपि अन्ये ये श्लोकाः सन्ति ते श्लोकाः अभ्यसनीयाः। यदि अभ्यासः क्रियते चेत् इतोपि सम्यक् गातुं शक्यते खलु। अन्ये अपि अन्यानि अपि बहूनि पद्यानि सन्ति, यथा तत्र अस्माकम् अभिज्ञानशाकुन्तले अपि इतोपि पद्यानि सन्ति। कालिदासस्य मन्दाक्रान्ता छन्दः बहु प्रियं छन्दः अस्ति। सः मन्दाक्रान्ता छन्दसि तु एकः ग्रन्थः एव रचितवान्। इतोपि अन्येषु महाकाव्य तथा तत्र नाम ऋतुसंहारे बहूनि पद्यानि मन्दाक्रान्ता छन्दसः सन्ति। तथा च विक्रमोर्वशीयं नाम नाटकं वर्तते महाकवि कालिदासस्य। तत्रापि मन्दाक्रान्ता छन्दसि पद्यानि सन्ति। इतोपि अन्यः कोऽपि इतोपि गातुं गास्यति वा अग्रे चलामः इदानीम्? अस्तु चेत् मन्दाक्रान्ता जलधि सडगैर्मुभौ न तौ तात् गुरु चेत्। लक्षणं सम्यक्तया पठन्ति चेत् इतोपि स्मरणे आगच्छति। अस्तु महोदय। हरि ओम्। हरि ओम् हरि ओम्। तत् पुनः एकवारम् अभ्यासं कारयतु महोदय। किम्? मन्दाक्रान्तछन्दः एकवारं लक्षणम् अभ्यासं कारयतु। अभ्यासः कारितः खलु। पुनः एकवारं महोदय। मन्दाक्रान्ता जलधि सडगैर्मुभौ न तौ तात् गुरु चेत्। अत्र मकारः नाम हलन्तः वर्तते है न। सडगैर्मुभौ मकारस्य स्पष्टोच्चारणं न भविष्यति। मन्दाक्रान्ता जलधि सडगैर्मुभौ न तौ तात् गुरु चेत्। पृथक्तया यदि उच्चारणं करिष्यन्ति तदा एव अभ्यासः भविष्यति। मन्दाक्रान्ता जलधि सडगैर्मुभौ मकारः हलन्तः वर्तते। सडगैर्मुभौ श्रूयते वा? अहम् एकवारं वदामि महोदय। मन्दाक्रान्ता जलधि षड्गैर् षड्गैर्भौ न तौ तात् गुरु चेत्। रू दीर्घ गुरु चेत्। गुरु चेत्। चेत् पश्यामः नाम इदानीं পড়াশোনা বাচ্চারা দেখে কিন্তু এরা পারেন না। এটা এইবারই বলে নার্সারি কেজি ওয়ানে দিলেইতো। এটা প্রি নার্সারি কভার করতে পারে না দুইবার। বিবেকানন্দ প্লে স্কুল সেকেন্ড লিঙ্ক দিতে। আর এটা দুইবার নার্সারি পড়ছে গো। তারপরেও যে এবিসিডি লেখা পারে না, কিচ্ছু পারে না, পেন্সিলটা লাইনগুলো চিনে না, কই লেখতো কি তা না। কোনো মতে সেরাং বেরাং লেখে তাও আইসে যেটা যথেষ্ট মানুষ বুঝে দিতে পারে। এটা কই থেকে কেজি ওয়ানের প্রেশার নিত, মা বাবা ছিল কেজি ওয়ানে দিত। संचयिता আমাকে তুমি শিখাইলাও রে। হ্যাঁ এবার কেজি ওয়ানে দিলাই, আর দেরি করতাম না। আমি মনে মনে কই বাচ্চা যে তো পারেন না নিতে, যে প্রেশার দিয়ে কি তো এটা আমি বুঝলাম। संचयिता দিয়ে কি তোমার বইটা রে কেজি ওয়ানে তাই কি এবিসিডি লেখাইবো খালি, স্পেলিং গুলো কে শিখাইবো। हरिओम हरिओम। আমার বাচ্চা যখন সবার মতো না, একটু তো টাইম নিয়ে দেওয়া দরকার। समयः नष्टः भवति, लिफ्ट करो। পড়তে হবে তা না, পড়বো তো হেল্প করবো। त्वं लिफ्ट करो। बेंगली वदन्ति। को होस्ट कोऽपि नास्ति। संचयिता महोदय भवान् एडमिन् खलु? न एडमिन् नास्ति। निष्कासयतु। संचयिता संचयिता सा एव होस्ट अस्ति।
हाँ महोदय। एषः एव होस्ट अस्ति कं तर्जयन्ती आसीत् बांग्ला भाषया कं तर्जयन्ती आसीत् क्षम्यतां महोदय। बहुवारम् इतः अस्माभिः नाम उच्चारितं न श्रुतमेव कुत्र स्थापितवती साइलेंट कृत्वा न जाने अस्तु हाँ चेत् मन्दाक्रान्ता छन्द विषये इदानीं अस्माभिः अधीतम् इतः परम् उदाहरणानि अपि भवद्भिः दृष्टानि एव इतः अग्रे अस्ति शार्दूलविक्रीडितं छन्दः सूर्याश्वैर्मसजस्तताः शार्दूलविक्रीडितम् सूर्याश्वैर्मसजस्तताः शार्दूलविक्रीडितम् सूर्याश्वैः नाम सूर्यैः द्वादशभिः अश्वैः सप्तभिश्च अत्र यतिः भवति नाम द्वादश अक्षरेषु तथा च सप्ताक्षरेषु अत्र अस्मिन् छन्दसि नाम शार्दूलविक्रीडिते द्वादश सप्तभिश्च यतिः अत्रापि सप्तदश वर्णाः भवन्ति गणयितुं शक्नुवन्ति अत्र गण व्यवस्था कीदृशी अस्ति चेत् मसजस् ततः गुरवः है ना पुनः मगणः सगणः जगणः सगणः तगणः तगणैः अत्रापि तगणद्वयं भवति पुनः एकः वर्णः अन्तिमे गुरु भवति तदा इदं छन्दः नाम शार्दूलविक्रीडितं छन्दः भवति उदाहरणे लक्षणे एव कथम् उदाहरणं घटते एकं वारम् अत्र अवलोकयितुं शक्नुवन्ति सूर्याश्वैः मगणः मसजस् सगणः ततास जगणः गुरवः सगणः शार्दूल तगणः विक्रीडि तगणः तं गुरुः दृष्टं वा कथं घटते अस्य उदाहरणम् अस्ति पश्यन्तु बहु प्रसिद्धः श्लोकः बहु प्रसिद्धं पद्यं वर्तते प्रतिदिनं भवन्तः स्मरन्ति या कुन्देन्दु तुषारहारधवला या शुभ्रवस्त्रावृता या वीणा वरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापः इतः अग्रेपि एकः शुक्लां ब्रह्मविचारसार परमाम् आद्यां जगद्व्यापिनीम् अत्रापि शार्दूलविक्रीडितमेव वर्तते अत्र उदाहरणे कथं दृश्यते एकं वारं द्रष्टुं शक्नुवन्ति इतोपि अन्यानि अपि बहूनि पद्यानि सन्ति यथा शिवमानसपूजायाः एकं पद्यमत्र दत्तमस्ति पुनः दुर्गासप्तशत्याः प्रथमाध्यायस्य ध्यानं वर्तते खड्गं चक्रगदेषु चापपरिघान् शूलं भुजुण्डीं शिरः अत्र इतोपि पश्यन्तु अभिज्ञानशाकुन्तलस्य बहु प्रसिद्धः श्लोकः पातुं न प्रथमं व्यवस्यति जलं युष्मास्वपीतेषु या नादत्ते प्रियमण्डनापि भवतां स्नेहेन या पल्लवम् आद्येवः कुसुमप्रसूतिसमये
यस्या भवत्युत्सवः सेयं याति शकुन्तला पतिगृहं सर्वैरनुज्ञायताम्। बहु प्रसिद्धः श्लोकः वर्तते अभिज्ञानशाकुन्तलस्य। अत्र पश्यन्तु शार्दूलं नाम किं भवति। शार्दूलम् इत्युक्ते सिंहशावकः, विक्रीडितम् इत्युक्ते नाम क्रीडनं, तस्य खेलनम् इति। शार्दूलस्य खेलनं यथा लघुगुरु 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 एवं तत्र तथैव अत्रापि गुरुः लघुः गुरुः लघुः गुरुः लघुः एवं प्रकारेण कालेन भवति। अत्र नाम लक्षणम् एवं घटते। पुनः अत्रापि उदाहरणं भवन्तः वदन्ति चेत् सम्यक् भवति। कः वदति इदानीं? अहं वदामि। हाँ रे रे हाँ हाँ वद। रे रे चातक सावधान मनसा मित्रक्षणं श्रूयताम् अम्बोधा बहवो हि सन्ति गगने सर्वेऽपि नैतादृशाः केचिद् वृष्टिभिराद्रयन्ति वसुधाम् गर्जन्ति केचित् वृथा यं यं पश्यसि तस्य पुरतो मा ब्रूहि दीनं वचः मा ब्रूहि दीनं वचः। सम्यक् सम्यक् अस्ति उच्चारणं, भवताम् उच्चारणं सम्यक् अस्ति आचार्य शैलेन्द्र। पाणेन बहु गीतवन्तः खलु। इतोपि कोऽपि वदति वा? अन्यानि बहूनि पद्यानि सन्ति। शार्दूल विक्रीडिते तो बहु पद्यानि सन्ति, बहवः श्लोकाः सन्ति। हरि ओम महोदय। धनंजय जी नमो नमः महोदय। नमो नमः। रे चातक अत्र द्वितीय पंक्ति मध्ये वदामि। दीपंजी द्वितीय पंक्ति मध्ये अत्र देवराणि नभूषयन्ति पुरुषं हारा न चन्द्रोज्ज्वला न स्नानं न विलेपनं न कुसुमम् नालङ्कृता मूर्धजा वाण्येका समलङ्करोति पुरुषं या संस्कृता धार्यते क्षीयन्ते खलु भूषणानि सततं भूषणं भूषणम्। अवगतं महोदय? किञ्चित् प्रयासं कृतवान्, तावत् सम्यक् न न सम्यक् अस्ति प्रयासः, भवतां प्रयासः समीचीनः। हम प्रयासं करोमि। निधि शर्मा वदतु। पातुं न प्रथमं व्यवस्यति क्षम्यताम् जलं पातुं न प्रथमं व्यवस्यति जलं युष्मास्वपीतेषु या नादत्ते प्रियमण्डनापि भवतां स्नेहेन या पल्लवम् आद्येव कुसुमो प्रसूति समये यस्याभवत्युत्सवः सेयं याति शकुन्तला प्रतिगृहं सर्वैरनुज्ञायताम्। सम्यक् सम्यक् गीतवती। सम्यक् प्रयासः। इतोपि कोऽपि गायति?
महोदय वदामि हाँ वा? धनञ्जय जी हाँ। किमपि वक्तुकामः आसीत् भवान् हा अत्र रे रे चातक एतत् द्वितीयपङ्क्तिमध्ये एतत् किम् अस्ति अम्भा अम्भोदा ओ, अम्भोध अत्र आकारः नास्ति अत्र नाम एवमस्ति अम्भो टैपिङ्ग् मिस्टेक् आसीत् अस्तु अम्भोदा एवमस्ति अस्तु अम्भोदा बहवो हि सन्ति गगने सम्यक् स्मारितवान् नो चेत् गणव्यवस्थायां दोषः भवति हा हा तदेव अस्तु अस्तु तृतीयं श्लोकम् एकवारं वदामि अस्तु केयूराणि न भूषयन्ति पुरुषम् हारा न चन्द्रोज्ज्वलाः न स्नानं न विलेपनं न कुसुमम् नालङ्कृता मूर्धजाः वाण्येकासमलङ्करोति पुरुषम् या संस्कृता धार्यते क्षीयन्ते खलु भूषणानि सततम् वाग्भूषणं भूषणम् वाह उत्तमम् अद्भुतं सम्यक् स्वरः रागः अपि सम्यक् सम्यक् गीतवान् गोपीनाथ जी किञ्चित् भिन्नरीत्या मम एकं किञ्चित् ऐडिया अन्यानि अपि पद्यानि गातुं शक्नुवन्ति अत्रैव यानि लिखितानि तदेव तान्येव गेयानि इति नास्ति कश्चन तत् अस्तु अन्यानि अपि पद्यानि येषां पार्श्वे शार्दूलविक्रीडितस्य सन्ति तानि पद्यानि गातुं शक्नुवन्ति गोपीनाथ जी वदन्तु किं कथयन्ति केयूराणि एव आमाम् अस्तु केयूराणि न भूषयन्ति पुरुषम् हारा न चन्द्रोज्ज्वला न स्नानं न विलेपनं न कुसुमम् नालङ्कृता मूर्धजा वाण्येका समलङ्करोति पुरुषम् या संस्कृता धार्यते क्षीयन्ते खलु भूषणानि सततम् वाग्भूषणं भूषणम् सम्यक् सम्यक् स्वरः सम्यक् अस्ति चेत् इदानीं निधि अत्र द्वितीया पङ्क्तिः तु परन्तु अत्र तु गुरु भवति न तु किमर्थं छायाबद्धकदम्बकम् हरि ओम् महोदय अत्र एकं श्लोकम् अस्ति रे रे चातक एतस्य किञ्चित् अर्थं वदति वा महोदय इदानीम् अर्थं यदि विचारयामश्चेत् अग्रे न भविष्यति अद्यैव केवलं समयः अस्ति इतोपि चेत् अर्थसन्दर्भे एकं वारं नीतिशतकम् अवलोकयन्ति चेत् तत्र सम्यक्तया वर्णितम् अर्थः तत्र प्रकटितः अस्ति इतोपि सम्यक् विस्तृत व्याख्या कृता वर्तते एकं वारं नीतिशतकम् अवलोकयन्तु तत्रत्यः एव प्रायः श्लोकः अयं नीतिशतकस्य महोदय का प्रश्न
एकः प्रश्नः अस्ति हा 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 तद् अस्ति न एकः श्लोकः देवानाम् इति मां मनन्ति मुनयः शान्तं कृतं चाक्षुषं सोऽपि शार्दूल विक्रीडिते एव आम् शार्दूल विक्रीडिते अस्तु अस्तु धन्यवादः हा हा अस्तु अत्रापि शिवमानस पूजा अस्ति रत्नैः कल्पितमासनं हिमजलैः ततः अन्तिमं पद्यमस्ति इदम् आत्मात्मं गिरिजामतिः सहचराः रनिंग एवं पठितुं शक्नुवन्ति धावं धावम् आत्मात्मं गिरिजामतिः सहचराः प्राणाः शरीरं गृहं पूजा ते विषयो भोगरचना निद्रा समाधिस्थितिः संचारः पदयोः प्रदक्षिणविधिस्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम् खड्गं चक्रगदेषु चापपरिघाञ्छूलं भुसुण्डीं शिरः तथैव अत्रापि तथैव द्वितीयाध्यायस्य ध्याने पंचमाध्यायस्य ध्याने इतोपि अष्टमाध्याय न तत्र द्वादशाध्यायस्य विद्युद्दाम समप्रभां मृगपतिस्कन्धस्थितां भीषणां द्वादशाध्यायस्य ध्यानं वर्तते तत् बहु शिखरणी नाम शार्दूल विक्रीडितस्य बहूनि पद्यानि सन्ति सर्वत्र प्राप्तुं शक्नुवन्ति अस्तु चेत् इदानीं हरि ओम महोदय हा वदतु शिव मानस पूजा मध्ये अन्तिम एकं पंचम श्लोकम् अस्ति न करचरण कृतं वाक्कायजं कर्मजं तत् किम् अस्ति किमस्ति कस्मिन् छन्दसि वर्तते वा किमस्ति कस्मिन् छन्दसि अस्ति महोदय एवं पृच्छतु भवान् पृच्छति किम् अस्ति अस्तु महोदय तत्र किमस्ति एकं वारं यदि लघुगुरु गणविचारः क्रियते प्रायः मालिनी अस्ति किम् करचरणकृतं वा मालिनी न मययुतेयं करचरणकृतं वा प्रायः स्यात् इति अहं विभावये परञ्च एकं वारं किम् ऐ कृत्वा लघुगुरु मध्ये विचारं कुर्वन्ति चेत् सम्यक्तया न मायय पश्यन्तु सर्वेपि ह्रस्ववर्णाः करचरण न मायय मालिनी एव आमां मालिनी अस्तु महोदय मालिनी छन्दः अस्तु चेत् अग्रे गच्छामः श्रद्धरा छन्दः अस्ति अत्र म्रभनैर्यानां क्रमेण त्रिमुनियतियुता श्रद्धरा कीर्तितेयम् मगणः रगणः भगणः नगणः त्रियगणैः अर्थात यगणत्रयं यगणः तदा श्रद्धरा नामकं वृत्तं भवति अत्र त्रिवारं मुनिषु यतियुता अर्थात सप्तसु 7 into 3 है ना इक्वल टू 21 चेत् 21 वर्णाः अत्र अस्मिन् नाम श्रद्धरा छन्दसि भवन्ति श्रद्धरा छन्दसि 21 वर्णाः भवन्ति म्रभनैर्यानां मगण म्रभनैर्यानां पश्यन्तु अत्र गणव्यवस्था कथं कृता वर्तते मगणः गुरुत्रयं
रगणः पश्यन्तु एकं वारं रगणः एवं पुनः भगणः आदिगुरुः न त्रिमु नियति नगणः पुनः युतास्र यगणः पुनः धराकी यगणः तितेयं यगणः चेत् अत्र अस्मिन् छन्दसि मगण रगण भगण नगण पुनः यगण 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 चेत् त्रग्धरा छन्दः भवति। अत्र 21 वर्णः बहु विस्तृत नाम बहु दीर्घं चरणं भवति, लम्बायमानं चरणम् अस्य छन्दसः भवति। अवगतं वा? त्रिमुनि इत्युक्ते सप्तमुनयः सप्तऋषयः प्रसिद्धाः सन्ति खलु। 7 ऋषि प्रसिद्ध है ना, 7 ऋषि आप लोग जानते होंगे, सप्तर्षि प्रसिद्ध हैं, इसीलिए इसमें मुनिषु ना त्रिमुनि यति युता, यति ही पुत्र भवति त्रिमुनिः मुनित्रयम् अर्थात सप्तसु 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 चेत् म्रभनैर्यानां क्रमेण अत्र सप्तक्षराः पुनः त्रिमुनियति युता पुनः 7 सप्त पुनः श्रद्धरा कीर्तितेयं पुनः सप्ताक्षराः एवं प्रकारेण अत्र यतिः भवति। चेत् श्रद्धरा छन्दसः लक्षणं पश्यन्तु। अभिज्ञानशाकुन्तलस्य मङ्गलपद्यमस्ति खलु, या सृष्टिः स्रष्टुराद्या वहति विधिहुतं याः वीर्या च होत्री ये द्वे कालं विधत्तः श्रुतिविषयगुणा या स्थिता व्याप्य विश्वं या माहुः सर्वबीज प्रकृतिरिति यया प्राणिनः प्राणवन्तः प्रत्यक्षाभिप्रपन्नस्तनुभिरवतु वस्ताभिरष्टाभिरीशः सप्त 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 इति ध्यानं दत्वा यदि वदन्ति चेत् सम्यक्तया उच्चारणं कर्तुं शक्नुवन्ति प्रभवन्ति। चेत् श्रद्धरा छन्दः म्रभनैर्यानां क्रमेण त्रिमुनियति युता श्रद्धरा कीर्तितेयं। लक्षणं कोऽपि वदति वा? म्रभनैर्यानां क्रमेण त्रिमुनियति युता श्रद्धरा कीर्तितेयम्। लक्षणं कोऽपि वदेत्? म्रभनैर्यानां क्रमेण त्रिमुनियति युता श्रद्धरा कीर्तितेयम्। तथैव उदाहरणे अपि शक्नुवन्ति, उच्चारणं कुर्वन्ति चेत् भविष्यति। उदाहरणमस्ति, उदाहरणं कोऽपि वदति वा? अन्यः श्लोकः वर्तते, पश्यन्तु। ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं। कुत्रत्यं पद्यमिदं जानन्ति वा? ध्यायेन्नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं। रुद्राष्टाध्यायी भगवतः शिवस्य ध्यानं वर्तते। विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पंचवक्त्रं त्रिनेत्रं। पंचवक्त्रम अर्थात पंचवक्त्रं पंचवक्त्रयुतं कः वर्तते? चेत् शिवः। उच्चारणं यदि कर्तुम् इच्छन्ति चेत् अत्र कर्तुं शक्नुवन्ति। बाणभट्ट विरचिते चण्डीशतके चण्डीशतकः वर्तते, चण्डीशतकं वर्तते। शतकं नाम पद्यं, पद्यकाव्यम् अस्ति, अत एव चण्डीशतकं। तस्मिन् चण्डीशतके सर्वाणि अपि पद्यानि
स्रग्धरा छन्दांसि निबद्धानि पश्यन्तु चण्डी शतकम् तत्र केवलं बाणभट्ट विरचितवान् बाणभट्टेन लिखितं चण्डी शतकं तत्र केवलं श्रद्धरा छन्दः एव सम्यक् बहु वस्तुतः श्रद्धरा छन्दे श्रद्धरा छन्दसि किम् ओज गुणयुक्ता रचना भवति पुनः समास बहुला भवति तत्र ओजसः प्राधान्यं भवति अतएव समास बहुला भवति तत्र काठिन्यं भवति नाम समास बहुला भवति समास बहुला यदा रचना भवति चेत् अवश्यमेव काठिन्यं तत्र भविष्यत्येव यथा बाणभट्टेन कादम्बरी लिखितं तत्र कथं काठिन्यम् अस्ति पश्यन् भवद्भिरधीतं स्यात् कदाचित् कादम्बरी बहु तत्र काठिन्ययुक्तानि पदानि वर्तन्ते चेत् तथैव अत्रापि ध्यायेयं रत्नपीठे सुखकल्पठे अत्र तु प्रायः किं सरलानि पद्यानि सन्ति परञ्च चण्डीशतके इतोपि बहु काठिन्यानि पदानि सन्ति समासबहुला रचना वर्तते कोऽपि गायति वा न गायति द्वितीयं श्लोकं परं ध्यायेन्नित्यं महेशं रजतगिरिनिभं चारुचन्द्रांवतंसं रत्ना गच्छति चित्रं सम्यक् अस्ति चित्रं न दृश्यते स्क्रीन गता स्क्रीन् चित्रं अस्ति स्क्रीन् गच्छति अस्तु आगतम् अत्र तु न आगच्छति महोदय न आगतः दृश्यते मह्यं तु दृश्यते खलु शेर् एव अस्ति एकवारं रिफ्रेश करोतु तत्र मीट मध्ये किं भवति अग्रे पृष्ठे भवति आम् दृश्यते महोदय दृश्यते अहम् एकवारं वदामि वदतु वदामि वा वदतु वदतु ध्यायेन्नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतांसं रत्नाकल्पोज्ज्वलाङ्गं पशुमृगवरा द्वितीहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्ववन्दं निखिलवयहरं पञ्चवक्त्रं त्रिनेत्रं सम्यक् अस्ति भ्रान्तिः अस्ति वा महोदय न सम्यक् अस्ति इतोपि नाम सर्वाणि पद्यानि सम्यक्तया यदा अभ्यासः क्रियते तदा इतोपि सम्यक् भवितुं शक्नोति अस्तु चेत् अत्र अधीतमेव चण्डीशतकम् एकं वारं पठन्तु भवन्तः चण्डीशतकस्य यदि PDF वाञ्छन्ति चेत् अहं समूहे प्रेषयिष्यामि चण्डीशतकस्य PDF चेत् इदानीम् अग्रे आर्या छन्दः वर्तते अत्र रागः नास्ति मात्रिकं छन्दः वर्तते यस्याः पादे प्रथमे 12 मात्रास्तथा तृतीयेऽपि 18 द्वितीये चतुर्थके 15 सार्या प्रथमे चरणे 12 मात्राः द्वितीये चरणे 18 मात्राः तृतीये चरणे 12 मात्राः तथा चतुर्थे चरणे 15 मात्राः भवन्ति इति एवं प्रकारेण विभागः वर्तते अस्मिन् छन्दसि आर्या छन्दसि नाम एतानि छन्दानि यानि भवद्भिः अधीतानि पूर्वोक्तानि
तानि छन्दांसि सर्वाणि अपि वार्णिकानि वार्णिकं छन्दः परञ्च अयम् इदं छन्दः आर्याछन्दः मात्रिकं छन्दः वर्तते है न अत्र नाम अस्मिन् छन्दसि मात्रायाः विचारः भवति तथैव आर्याछन्दसः अन्यानि उदाहरणानि वृन्दावने सलीलं बलगुद्रुम ताण्डनिहित निहिततनुयष्टिः स्मेरमुखार्पितवेणुः कृष्णो यदि मनसि कस्वर्गः इदं नाम बहु प्रसिद्धं छन्दः नास्ति परञ्च तथापि किं रचनाः सन्ति अस्मिन् छन्दसि यथा आर्या सप्तसती एकः ग्रन्थः वर्तते तथा च अभिज्ञानशाकुन्तलस्य द्वितीयं पद्यं यदि स्मरन्ति चेत् तत्र आपरितोषात् विदुषां न साधु मन्ये प्रयोगविज्ञानं बलवदपि शिक्षितानाम् आत्मन्यप्रत्ययं चेतः अत्रापि आर्याछन्दः वर्तते परिचरितव्याः सन्तः यद्यपि कथयन्ति नो सदुपदेशम् तत्र शृङ्गारशतके अपि कानिचित् पद्यानि सन्ति भर्तृहरिविरचितं शृङ्गारशतके तथा च इतोपि एकं शतकम् अस्ति खलु नीतिशतकं शृङ्गारशतकम् एकम् इतोपि वैराग्यशतकं तत्रापि वैराग्यशतकं तत्रापि आर्याछन्दसः कानिचित् पद्यानि सन्ति चेत् भवन्तः तत्र अधीतुं शक्नुवन्ति प्रायः अस्माकं कृते एतानि एव आवश्यकानि आसन् इतोपि सन्ति एकं वारं वृत्तरत्नाकरं क्रीणन्तु भवन्तः है ना खरीद लीजिए और उसको एक बार पढ़िए आद्योपांत पढ़ेंगे तो छंद के तो मर्मज्ञ हो जाएंगे ये मैं हरिओम महोदय शिव शंकर हाँ हरिओम महोदय हाँ महोदय हाँ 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 अलङ्कारस्य कक्षा भवितुं शक्यते वा अलङ्कारविषये विचारयामः एकं वारं कुर्मः प्रथमं यदि भविष्यति चेत् सम्यक् एव चिन्ता नास्ति पश्यामि एकं वारं नो चेत् अत्रैव चालयामः महोदय हाँ अद्य किं कक्षा समाप्तं वा हाँ हाँ अद्य कक्षा समाप्ता श्वः किमस्ति नाम समापनसत्रमस्ति केवलं समारोपानुष्ठानमस्ति वा हाँ हाँ समारोपणकार्यक्रमः वर्तते श्वः इतोपि वर्गः भविष्यति वा कदाचित् तादृशं हाँ वर्गाः भविष्यन्ति इतोपि इदानीं वस्तुतः किमस्ति संस्कृतसप्ताहमहोत्सवः जायमानः वर्तते चेत् इदानीं 7 दिवसात्मकः विरामः अस्ति चेत् इतोपि अग्रे कदाचित् कक्षाः भविष्यन्ति अन्येषां भविष्यन्ति विचारयामः यदि अहं रिक्तः भविष्यामि चेत् अहं स्वीकरिष्यामि अत्र निष्कर्षः कक्षा भविष्यति चेत् सूचयन्तु कृपया अवश्यम् अवश्यम् अत्र निष्कर्षम् एकं वारं सावधानेन शृण्वन्तु अनन्तरं विश्रान्तिं कुर्मः सम्पूर्णमपि वाङ्मयं भारतीयज्ञानपरम्परा छन्दो युक्ता वर्तते है ना बहुवारम् अहम् उक्तवान् तथापि एकं वारं सामान्यं लिखितवान् अस्मि छन्दशास्त्रे नैपुण्यं वाप्तुं नितराम् अभ्यासः एव कारणं बहुवारम् उक्तवान् इदमपि पद्यं स्वीकृत्य गणव्यवस्थां सम्यक् विचिन्त्य भवद्भिः नाम सम्यक्तया अभ्यासः करणीयः इत्येव अस्य निष्कर्षः अस्ति अस्याः कक्षायाः निष्कर्षः एतदेव चेत् इदानीं सर्वेभ्यः धन्यवादः पुनः धन्यवाद वचांसि श्वः उच्यते चेत् कृपया सर्वे आगच्छन्तु श्वः है ना श्वः आगच्छन्ति न वा अस्माकमपि किमपि कार्यमस्ति वा शिवताण्डवं श्रावयति महोदय भवतां कृते आमां बहु समीचीनं शिवताण्डवं श्रावयति श्रावयतु एकं पद्यं श्रावयतु चिन्ता नास्ति
नमो नमः। अथ शिवताण्डस्तोत्रम्। जटाटवीगलज्जलप्रवाहपावितस्थले गलेवलम्ब्यलम्बिताम्भुजङ्गतुङ्गमालिकाम् डमड्डमड्डमड्डमन्निनादवड्डमर्वयम् चकार चण्डताण्डवं तनोतु नः शिवः शिवम्। जटाकटाह सम्भ्रमभ्रमन्निलिम्बनिर्झरी विलोलबीचिवल्लरी विराजमानमूर्धनि धगद्धगद्धगज्ज्वलत्ललितपावके किशोरचन्द्रशेखरे रते प्रतिक्षणं मम धराधरेन्द्रनन्दिनी विलासबन्धुबन्धुरस् पुरद्दिगन्तसन्तति प्रमोदमानमानसे कृपाकटाक्षधोरणी निरुद्धदुर्धरापदी क्वचिद्दिगम्बरे मनो विनोदमेतु वस्तुनि जटाकटाः जटाभुजङ्ग बहुत समीचीनं। बहु उत्तमं महोदय, बहु सम्यक्, बहु सम्यक्। बहु समीचीनं। संस्कृत भाषा जानाति वा? किञ्चित् किञ्चित् जानाति। तस्य आयुः कियत् अस्ति महोदय? वयः बालकेन्द्र प्रेषयन्तु महोदय। षड्वर्षीया वर्तते, षड्वर्षीया। बालकेन्द्र प्रेषयन्तु। बहु उत्तमं, बहु उत्तमं। नाम किम्? अत्रैव चालयामि अहं बालकेन्द्रम्, अहमेव शिक्षयामि। अत्र तु नाम किं महोदय? भवतः पुत्रस्य नाम किम्? प्रथमेशः। प्रथमेशः? आमां, प्रथमेशः, प्रथमेश तिवारी। घर में राघव। अत्र नाम संस्कृत भारते बालकेन्द्रं प्रत्येकं शनिवासरे। अत्रापि चलति, कुत्रापि बालकेन्द्रं चालयन्ति छात्राः। महोदय सर्वं PDF प्रेषयति वा एकवारं ग्रुप् मध्ये? सर्वं स्लैड् इत्यादिकं ये छन्दसाम् अस्ति प्रेषयति वा? इतोपि शुद्धीकरणं करोमि, अनन्तरं समूहे प्रेषयिष्यामि अवश्यं। धन्यवादः महोदय। अलङ्कार विषये एवं नाम तत् सूचयन्तु, अलङ्कार विषये भवति चेत्। तावत् अलङ्कार शास्त्रे एव पठामि, परन्तु विशिष्य रूपेण यानि नाम अलङ्काराः सन्ति तान् एकवारं नाम केवल अलङ्कार एव पठामि। वरं चर्चां कुर्मः अवश्यं। हरि ओं महोदय, नमो नमः, शुभरात्रि। इतोपि भवतां कृते संस्कृतसप्ताहस्य अस्माकं रामकृष्णनगर जनपद पक्षतः भवतां कृते शुभकामनाः अस्ति। धन्यवादः, धन्यवादः। भवतां कृते शुभकामनाः। चेत् श्वः आगच्छन्तु, है न? निश्चयेन सर्वैः सह चर्चां कुर्मः पुनः किञ्चित् अस्मिन् सन्दर्भे एव, नो चेत् पुनः मिलामः। शान्तिमन्त्रं वदामः। शान्तिमन्त्रं विना मागच्छन्तु। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। अस्तु, शुभरात्रिः सर्वेभ्यः। श्वः मिलामः। अस्तु अस्तु, नमो नमः।